ಶ್ರೀ ಗಣಪತಿ ಗಕಾರ ಅಷ್ಟೋತ್ತರ ಶತನಾಮ ಶತನಾಮಸ್ತೋತ್ರ ॐ गकाररूपो गम्बीजो गणेशो गणवन्दितः गणनीयो गणो गण्यो गणनातीतसद्गुणः गगनादिकसृद्गङ्गासुतो गङ्गासुतार्चितः गङ्गाधरप्रीतिकरो गवीषेढ्यो गदापः गदाधरनुतो गद्यपद्यात्मककवि त्वदः गजास्यो गजलक्ष्मीवान् गजवाजीरथप्रदः गञ्जा गणोत्तमः गण्डदानाञ्चितो गन्ता गण्डोपलसमाकृतिः गगनव्यापको गम्यो गमानादिविवर्जितः गण्डदोषहरो गण्डभ्रमभ्रमरकुण्डलः गतागतज्ञो गतिदो गतं मृत्युर्गतोद्भवः गन्धप्रियो गन्धवाहो गन्धसिन्दुरमृदङ्गः गन्धादिपूजितो गव्यभोक्ता गगादिसन्नुतः गरिष्ठो गरभिद् गर्वहरो रोगरलिभूषणः गविष्ठो गर्जितारावो गभीरहृदयोगदी गदी गलत्कुष्टहरो गर्भप्रदो गर्भार्भरक्षकः गर्भाधारो गर्भवासी शिशुज्ञानप्रदायकः गरुत्मत्युल्यजवनो गरुडध्वजवन्दितः गयोडितो गयाश्राद्धफलदश्च गयाकृतिः गदाधरावतारी च गन्धर्वनगरार्चितः गन्धर्वगानसन्तुष्टो गरुडाग्रजवन्दितः गणरात्रसमाराध्यो ग्रहणस्तुतिसाम्यदिः गर्ताभनाभिर्गव्योतिः दीर्घतुण्डो गबस्तिमान् गर्हिताचारदूरश्च गरुडोपलभूषितः गजारिविक्रमो गन्धमूषवाजी गतश्रमः गहनो गहनस्तमुनिस्तुतः गवयच्चिद्घण्डकभिद्गर्हारपथवारणः गजदन्तायुधो गर्जद्रिभुज्ञो गजकर्णिकः गजचर्मामयच्छेत्था गणाध्यक्षो गणार्चितः गणिकानर्तनप्रीतो गच्छन् गन्धफली गन्धकादिरसाधीशो गणकानन्ददायकः गर्भादिजनुहर्ता गण्डकीगाहनोत्सुकः गण्डूषी कृतवा गरिमालाघिमादिदः गवाक्षवत्सौधवासि गर्भितो गर्भिणीनुतः गन्धमादनशैलाभो गण्डभेरुण्डविक्रमः गदितो गद्गदारावसंस्तुतो गह्वरीपतिः गजेशाय गरीयसे गद्येज्यो गतभीर्गदितागमः गर्हणीयगुणाभावो गङ्गादिकशुचिप्रदः गणनातीतविद्या श्रीबलायुष्यादिदायकः एवम् श्रीगणनाथस्य नाम्नामष्टोत्तरशतम् पठनाच्छ्रवणात् पुंसाम् श्रेयः प्रेमप्रदायकम् पूजान्ते यः पठेन्नित्यम् प्रीतः सन्तस्य विघ्नराट् यम् यम् कामयते कामम् तम् तं तम शीघ्रं प्रयच्छति दूर्वायाभ्यर्चयन् देवामेकविंशतिवासरान् एकविंशतिवारम् यो नित्यं स्तोत्रं पठेद्यदि तस्य प्रसन्नो विघ्नेशः सर्वान् कामान् प्रयच्छति इति श्री गणपतिगकाराष्टोत्तरशतनामस्तोत्रम्